ఓం నమో వ్రాతపతకే నమః కిడపటే నమః ప్రపదపతయే నమస్తే స్థలం భోదరాయ ఏకదంతాయ విఘ్నవినాశినే సుదాయ శ్రీవరదనమోదయే నమో నమః ఇంపకాయుష్ణే పాదరాయ ధీరన్నోదయాదే సమస్తాపరాధక్షమాపణార్థం సర్వరక్షార్థం సర్వమంగళప్రాప్త్యర్థం अलंकार आनंद कर्पूर नीराजनं समर्पयामि आचमनीयं समर्पयामि रक्ष रक्षान्धारयामि ओम हरा पास्पुण्यवान् भवते चन्द्रभावा अपां पुष्पं पुष्पवान् प्रजावान् वसवान् भवते यो वेदादौ स्वरः प्रोक्त वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेतस्य परस्य महेश्वरः आत्मप्रदक्षिणः यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वर नल प्रार्थना मणिंग एकदन्तं महाकायं तप्तकाञ्जनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जे कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुविलं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् पुत्रावान् धनवान् लभेत् विनायकवरं देहि महात्मन्मोदकप्रिया निर्विघ्नं कुरु मे कार्यं ममाभीष्टप्रदो भव प्रसीद देवदेवेशा प्रसीद गणनायक ईप्सितं मे वरं देहि परत्र च वराङ्गतिं नमस्ते भिन्नदन्ताय नमस्ते हरसूनवे ममाभीष्टप्रदो भूयाद्विनायक नमोऽस्तुते ध्यायेन्नित्यं गणेशं परमसुखेतं ध्यानसंस्थं त्रिनेत्रम् एकं देवन्दनेकं परमसुखेतं देवदेवं प्रसन्नं शुण्डादण्डाड्यकण्डोद्गलितमतजलोल्लोलमत्तालिमालं श्रीमंदं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि वल्लभाशक्ति महागणपति स्वामिने नमः आयुर्देहि धनं देहि विद्यां देहि महेश्वरे समस्तमखिलान् देहि देहि मे परमेश्वरे पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे रूपं देहि जगन् देहि यशो देहि दृढो जगे पत्रें मनोरमान् देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां नमस्कार मणिंग ओम क्लीं कृष्ण क्लीं देवकेशद गोविंद वासुदेव जगत्पते देवेन्द्रं कृष्णं दाभासरणं ददः देवदेव गण्डात् गोत्रपतिर्प्रभो देवेन्द्रं शीघ्रम् आयुष्मन्दं यशस्विनाम् उदयदाने भगवन्तस्य भवतप्रवृत्तवतमध्ये अड्ढा उदयदा भगवान् सुवदस्य भगये भगवागवस्तते भास्तेन वयं भगवन्तस्य तद्वा भग सर्वैज्ञामे विसरा भगवरयेता भवेग योर्सार्वतधिक्रामे सुजिगे पदाय अर्वाचेन वसवत भगन्नार्दयवा स्वावाजिनः स्वावधेर्गावधेर्नवढास वीरवधे सद्वत्सन्त भद्राः कृतन्दखाडाव सदप्रवेष्टवदा भागजगर्णदे भागवप्रेतकर्मा भागिरं गुरु भों श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वस्वाडय स्वाहा स्वाहा उदयदाने भगवन्तस्य भवतप्रवृत्तवतमध्ये अड्ढा उदयदा भगवान् सुवदस्य भगये भगवागवस्तते भास्तेन वयं भगवन्तस्य तद्वा भग सर्वैज्ञामे विसरा भगवरयेता भवेग योर्सार्वतधिक्रामे सुजिगे पदाय अर्वाचेन वसवत भगन्नार्दयवा स्वावाजिनः स्वावधेर्गावधेर्नवढास वीरवधे सद्वत्सन्त भद्राः कृतन्दखाडाव सदप्रवेष्टवदा भागजगर्णदे भागवप्रेतकर्मा भागिरं गुरु भों श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वस्वाडय स्वाहा स्वाहा ओम नमो व्रातपतये नमः कीडपटे नमः प्रपदपतये नमस्ते स्थलं भोदराय एकदन्ताय विघ्नविनाशिने सुदाय श्रीवरदनमोदये नमो नमः इंपकायुष्णे पादराय धीरन्नोदयादे समस्तापराधक्षमापणार्थं सर्वरक्षार्थं सर्वमङ्गलप्राप्त्यर्थं अलंकार आनंद कर्पूर नीराजनं समर्पयामि आचमनीयं समर्पयामि रक्ष रक्षान्धारयामि ओम हरा पास्पुण्यवान् भवते चन्द्रभावा अपां पुष्पं पुष्पवान् प्रजावान् वसवान् भवते
यो वेदादौ स्वरः प्रोक्त वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेरस्य परस्य महेश्वरः आत्मप्रदक्षिण यानि कानि च पापानि जन्मान्तरकृतानि च तानि विनश्यन्ति प्रदक्षिणपदे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वर நல்ல பிரார்த்தனை பண்ணிங்க एकदन्तं महाकायं तप्तकाञ्जनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जे कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुविलं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् पुत्रावान् धनवान् लभेत् विनायक वरं देहि महात्मन्मोदकप्रिया निर्विघ्नं कुरु मे कार्यं ममाभीष्टप्रदो भव प्रसीद देवदेवेशा प्रसीद गणनायक ईप्सितं मे वरं देहि परत्र च वराङ्गतिं नमस्ते भिण्डदन्ताय नमस्ते हरसूनवे ममाभीष्टप्रदो भूयात् विनायक नमोऽस्तु ते ध्यायेन्नित्यं गणेशं परमसुखेतं ध्यानसंस्थं त्रिनेत्रम् एकं देवन्दनेकं परमसुखेतं देवदेवं प्रसन्नं शुण्डादण्डाड्यकण्डोद्गलितमदजलोल्लोलमत्तालिमालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि वल्लभाशक्तिमहागणपतिस्वामिने नमः आयुर्देहि धनं देहि विद्यां देहि महेश्वरे समस्तमखिलान् देहि मे परमेश्वरे पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे रूपं देहि जगन् देहि यशो देहि दृढो जगे पत्रें मनोरमान् देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां बोर्ड नमस्कार मणिंग ओम क्लीं कृष्ण क्लीं देवके सदगोविन्द वासुदेव जगत्पते देवेन्द्रं कृष्णं दाभासरणं गतः देवदेव जगन्नाथ गोत्रपतिर्प्रभो देवेन्द्रं शीघ्रम् आयुष्मन्तं यशस्विनाम्